श्रीगुरुभ्यो नमः। श्रीलक्ष्मी गायत्री मंत्रस्तुतिः। श्रीर्लक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतः सद्मनि हृत्पद्मे वसतु विष्णुना साकम्। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। सच्चित्सुखत्रयी मूर्ति सर्वपुण्यफलात्मका सर्वेशमहिषी मह्यमिन्दिरेष्टं प्रयच्छतु। विद्या वेदान्तसिद्धान्तविवेचनविचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु। तुरीयाद्वैतविज्ञानसिद्धिसत्ता स्वरूपिणी सर्वतत्त्वमयी मह्यमिन्दिरेष्टं प्रयच्छतु। वरदा भयदाम्बोजधरपाणिचतुष्टया वागीसजननी मह्यमिन्दिरेष्टं प्रयच्छतु। रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भाविता मह्यमिन्दिरेष्टं प्रयच्छतु। नीत्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिं कुलस्य प्राप्नुयुर्मह्यमिन्दिरेष्टं प्रयच्छतु। यन्त्रमन्त्रक्रियासिद्धिरूपा सर्वसुखात्मिका यजनादिमयी मह्यमिन्दिरेष्टं प्रयच्छतु। भगवत्यच्युते विष्णावनं ते नित्यनिवासिनी भगवत्यमला मह्यमिन्दिरेष्टं प्रयच्छतु। गोविप्रवेदसूर्याग्नि गङ्गा बिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्टं प्रयच्छतु। देवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यमिन्दिरेष्टं प्रयच्छतु। वक्तियो वचसा नित्यं सत्यमेव न चानृतं तस्मिन् रमते मह्यमिन्दिरेष्टं प्रयच्छतु। स्यमन्तकादिमणयो यत्प्रसादांशकांशकाः अनन्तविभवा मह्यमिन्दिरेष्टं प्रयच्छतु। धीराणां व्यासवाल्मीकिपूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यमिन्दिरेष्टं प्रयच्छतु। महानुभावैर्मुनिभिः महाभागैस्तपस्विभिः आराध्य प्रार्थिता मह्यमिन्दिरेष्टं प्रयच्छतु। हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा या मूलप्रकृतिर्मह्यमिन्दिरेष्टं प्रयच्छतु। दिया भक्त्याभिया वाचा तपः शौचक्रियार्जवैः सद्भिः समर्चिता मह्यमिन्दिरेष्टं प्रयच्छतु। योगेन कर्मणा भक्त्या श्रद्धया श्रीः समाप्यते सत्याशौचपरैर्मह्यमिन्दिरेष्टं प्रयच्छतु। योगक्षेमौ सुखादीनां पुण्यजानां निजार्धिने ददाति दयया मह्यमिन्दिरेष्टं प्रयच्छतु। नः शरीराणि चेतासि करुणानि सुखानि च यददीनानि सा मह्यमिन्दिरेष्टं प्रयच्छतु। प्रज्ञामायुर्बलं वित्तं प्रजामारोग्यमीशतां यशः पुण्यं सुखं मह्यमिन्दिरेष्टं प्रयच्छतु। चोरारिव्यालरोगार्नग्रहपीडानिवारिणी अनीतिरभयं मह्यमिन्दिरेष्टं प्रयच्छतु। दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं यावहते मह्यमिन्दिरेष्टं प्रयच्छतु। या देव्यव्याजकरुणाया जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु।
ब्रह्मण्यसुब्रह्मण्योक्तां गायत्र्यक्षरसंहिताम् इष्टसिद्धिर्भवे नित्यं पठतामिन्दिरास्तुतिम् इति श्रीलक्ष्मी गायत्री मंत्रस्तुतिः संपूर्णं शुभम्।